व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इत्यामुक्पटले सम्बद्धा समेपि विद्वांसाः समेपि जिज्ञासवः छात्राः सहृदया सज्जनाः एतस्य संस्कृत शौर्यम् इत्यामुक्पटलस्य संरक्षकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य प्रथमाह्निकस्य तत्रापि स्त्रियामिति सूत्रस्य व्याख्यानं भवति। साम्प्रतं स्त्रियामिति सूत्रे विचारः यः जायते यत् सूत्रेऽस्मिन् स्त्रियाम् इत्यस्य सम्बन्धः कुत्र भवेत्, किञ्च स्वरूपम् एतस्य स्यात्, यत् स्त्रियाम् इत्यर्थे वर्तमानात् प्रातिपदिकात् अत्र तावादयः प्रत्ययाः भवन्तु अथवा तत्र स्त्री समानाधिकरणात् प्रातिपदिकात् तावादयः प्रत्ययाः भवन्तु। स्त्रियाम् अभिधेयायां वर्तमानात् प्रातिपदिकात् टावादयः भवन्तु अथवा स्त्री समानाधिकरणात् प्रातिपदिकात् टावादयः भवन्तु। एतस्मिन् विषये तत्र विचारः सञ्जातः। पक्षद्वयेपि अनेके दोषाः उत्थापिताः। तेषां दोषाणां निराकरणम् अपि भाष्यकारः तत्र प्रास्तौत्। अनन्तरं तत्र एकं पक्षम् अर्थात् स्त्री समानाधिकरणात् प्रातिपदिकात् टावादयः भवन्तु इत्यर्थम् आदाय तत्र स्वकीयान् विचारान् प्रास्तौत्। अतः स्त्रियां यत् प्रातिपदिकं वर्तते तस्मात् टावादयः भवन्ति, स्वार्थे ते भवन्ति इति प्रतिपादितम्। अधुना प्रथमं पक्षं यत् आदे साम्प्रतं तु इमं द्वितीयं पक्षम् आदाय एतत् कथनं वर्तते भाष्यकारस्य। प्रथमः यः पक्षः स्त्रियाम् अविधेयायां तत्र वर्तमानात् प्रातिपदिकात् टावादयो भवन्ति इत्ययम् अर्थः चेत् स्वीक्रियते स्त्रियाम् इत्यधिकारे, तर्हि ये दोषाः पूर्वं दत्ताः तेषां समाधानं भवितुमर्हति न वा इति विचार्य भाष्यकारः कथयति अथवा पुनरस्तु स्त्रियाम् अविधेयायाम् इति। स्त्रियाम् अविधेयायां यत् प्रातिपदिकं तस्मात् टावादयः भवन्ति इत्ययं तत्र पक्षः स्वीकरणीयः इति अथवा इत्यनेन भाष्यकारः पुनः उक्तवान्। तत्र भाष्यकारः एव पूर्वोक्तान् दोषान् स्मारयति। ननु चोक्तं स्त्रियाम् इति स्त्र्यर्थाभिधाने चेट्टावादयः द्विवचन बहुवचनानेक प्रत्ययानुपपत्तिः स्त्र्यर्थस्य च प्रातिपदिकार्थत्वात् स्त्रियामिति लिङ्गानुपपत्तिरिति। एवम् अत्र दोषः अत्र पूर्वं यः दोषः दत्तः आसीत् अत्र स्त्र्यर्थाभिधाने चेत् टावादयः द्विवचन बहुवचनानेक प्रत्यानुपत्तिः अर्थात् स्त्र्यर्थाभिधाने चेत् टावादयः इत्युच्यते। तर्हि द्विवचन बहुवचनयोः अनुपत्तिः स्यात्। कुमार्यौ कुमार्यः इति न स्यात्, किशोर्यौ किशोर्यः इति न स्यात्। कथास्माद्धेतु न स्यात्
यतो हि स्त्रियाम् इत्यत्र एकवचनं वर्तते एकत्वात् स्त्रीत्वस्य और सर्वत्र स्त्रीत्वम् एकमेव भवति बहुष्वपि स्त्रीषु तत्र स्त्रीत्वम् एकमेव एकस्यामपि स्त्रियां तत्र एक स्त्रीत्वम् एकमेव अतः अत्र एकः अयम् अर्थः स्त्रीत्वानां तस्य एकत्वात् एकवचनमेव सर्वत्र प्राप्नोति अनेक प्रत्ययानुपपत्तिश्च अनेकश्च प्रत्ययानुपपद्ये गार्ग्यायणी यत्र अनेक प्रत्यय एकेन प्रत्ययेनैव स्त्रियार्थस्य उक्तत्वात् अन्यस्य प्रत्ययस्य तत्र प्राप्तिः स्यात् तथा गार्ग्याणि इत्यत्र यः प्रत्ययोऽपि वर्तते स्फाय तत्र एवं तत्र स्फ इति प्रत्ययोऽपि वर्तते अरे अत्र प्रत्ययद्वयस्य प्राप्तिर्न स्यात् एवं करिशगन्ध्या इत्यत्र कालितरा इत्यत्र अत्रापि अन्यस्य प्रत्ययस्य प्राप्तिर्न स्यात् किं कारणम् एकत्वात् स्त्रीत्वस्य एकः अर्थः स्त्रीत्वानां तस्य एकेन उक्तत्वात् द्वितीयस्य प्रयोगेण न भवितव्यम् एव रूपेण प्रतिपादितम् एवं तत्र प्रत्ययानुपत्ति कथिता वर्तते स्त्रर्थस्य प्रातिपदिकत्वात् स्त्रियमिति लिंगानुपत्ति स्यात् अर्थात् ईकारः इति प्रत्ययः न भवितुमर्हेत् एते दोषाः तत्र दत्ताः आसन् एतद् विषये भाष्यकारः तावत् अत्र कथयति एवं नास्ति नैष दोष एते पूर्व कथिताः दोषात्र न भवन्ति गुणवचनस्य च आश्रयतः लिंगवचन भावात् गुणवचनानां हि शब्दानाम् आश्रयतः लिंगवचनानि भवन्ति गुणवचनानां हि शब्दाः गुणस्य वाचकाः गुणाः उच्यन्ते अनेन इति गुणवचनाः गुणाः उच्यन्ते अनेन इति गुणवचनाः गुणवचनानां शब्दानाम् आश्रयतः लिंगवचनानि भवन्ति यथा तत्र यतो हि गुणवाचकाः शब्दाः स्वतः तत्र न भवन्ति गुणिनम् आदाय भवन्ति अतः आश्रयतः तेषां लिंगादिकं भवति यथा अत्र गुणवाचकः शब्दः अत्र वर्तते शुक्ल इति शब्दः शुक्ला शाटी शुक्लं वस्त्रं शुक्लः घटः अत्र शुक्ल शब्दः तस्य आश्रयः घटः भवति घटः पुल्लिङ्गतः शुक्ल शब्दो पुल्लिङ्गः भवति शाटिका तत्र आश्रयः सः आश्रयः स्त्रीलिङ्गः शाटिका इति शब्दः तत्र आश्रयी तत्र भवति गुणः शुक्लः तत्र शुक्ला शाटिका इति स्त्रीलिङ्गः प्रयुक्ते एवं वस्त्र इत्यत्र शुक्लं वस्त्रमिति प्रयुज्यते तो अत्र एवं तथा प्रयोगः जायते गुणवचनानां शब्दानाम् आश्रयतः लिङ्गवाचनं भवति शुक्लं वस्त्रं शुक्ला शाटी शुक्लः कम्बलः शुक्लौ कम्बलौ शुक्लाः कम्बलाः एवं रूपेण प्रयोगः भवति तर्हि यदा आश्रयः पुल्लिङ्गः स्त्रीलिङ्गः नपुंसकलिङ्गः तर्हि गुणवाचकोऽपि शब्दः स्त्रीलिङ्गः पुल्लिङ्गः नपुंसकलिङ्गो भवति आश्रयशब्दः एकवचनान्तः द्विवचनान्तः बहुवचनान्तः तर्हि गुणवाचकोऽपि शब्दः एकवचनान्तः द्विवचनान्तः बहुवचनान्तः भवति यदा अत्र शुक्लः कम्बलः शुक्लौ कम्बलौ शुक्लाः कम्बलाः इति भवति तो यदसौ द्रव्यं श्रितो भवति गुणः तस्य यल्लिङ्गं वचनं च तद्गुणस्यापि भवति यदसौ द्रव्यं श्रितो भवति गुणः यद् द्रव्यम् असौ श्रितः भवति आश्रयति इत्यर्थः तस्य द्रव्यस्य यल्लिङ्गं तस्य द्रव्यस्य यद्वचनं तद्गुणस्यापि भवति गुणवाचकशब्दस्य भवति एवं द्रव्यं श्रितो भवति स्त्रीत्वं गुणः तस्य यल्लिङ्गं वचनं च तत् स्त्रीत्वस्यापि भविष्यति अतः न कश्चन दोषः अतएव अत्र एतस्मिन् विषये व्याख्याने कैयटः प्रतिपादयति यद्यपि गुणमात्रे प्रत्ययः क्रियते तथापि गुणगुणो अभेद विवक्षायां स्वाभाविकात्वाद् वा
गुण प्रधान भाव व्यवस्थायाः कुमारी शब्देन द्रव्यस्यैव अभिधानात् तद्गत संख्या निमित्ता वचनोपपत्तिः। यदा एका कुमारी तर्हि तत्र एकवचनम्, यदा तत्र द्वे कुमार्यौ तर्हि द्विवचनम्, यदि बह्व्यः कुमार्यः सन्ति तत्र बहुवचनम्। अत्र कुमारी रूपं द्रव्यमाश्रित्य तत्र स्त्रीत्वम् अपि तत्र स्त्रीत्वेऽपि द्वित्वं बहुत्वम् एकत्वं च स्यात्। द्रव्यवाचिना च नित्यं सामानाधिकरणं, यत् द्रव्यवाचिना सह लिंगबोधक शब्दानां नित्यं सामानाधिकरणं भवति। अत्र प्रमाणं भवति कः, तत्र भर्तृहरि कथनं प्रमाणम् अत्र वर्तते। सोऽयमित्यभिसम्बन्धात् आश्रयं प्रतिपद्यते, स्त्रीत्वं स्वभाव सिद्धो वा गुणभाव विपर्ययः इति कथनं वर्तते। सोऽयं गुणवाचकः शब्दः अभिसम्बन्धात् आश्रयं प्रतिपद्यते, आश्रयस्य प्रतिपादनं करोति। तो एवं रूपेण स्त्रीत्वं स्वभाव सिद्धः, स्त्रीत्वं स्वभाव सिद्धः स्त्रीत्वं वर्तते। गुणभाव विपर्ययः, गुणभावेन गुणाश्रयः यः भावः पदार्थः तदनुसारेण अत्र आश्रयभेदेन तद्गत संख्यायाः प्रतीतिः भवति। तद्गत तत्र वचनस्य प्रतीतिः भवति। एवमेव तत्र तस्य तद्गतस्य स्त्रीत्वस्य प्रत्यार्थं तत्प्रत्ययस्यापि प्रयोगः भवति। यदप्युच्यते अनेक प्रत्ययानुपपत्तिः इति, अर्थात अनेक प्रत्यापत्तिः न भवितुमर्हेत्। यथा गार्ग्याणि इत्यत्र कालितरा इत्यत्र काली इत्यत्र ङि प्रत्ययो वर्तते, त्रप् प्रत्ययो वर्तते, प्रत्ययद्वयस्य गार्ग्याणि इत्यत्र य प्रत्ययोऽपि वर्तते, श्फ प्रत्ययो वर्तते, प्रत्ययद्वयस्य तत्र प्राप्तिः न भवितुमर्हेत्। तत्र किमुच्यते इत्थम्, उच्यते भावस्य च भावयुक्तत्वात्, भावः भावेन युज्यते। तद् यथा ईशिरिणा निमन्त्रिश्च निमन्त्रिण, तद् यथा इशिः इशिना निमन्त्रिश्च निमन्त्रिण। अत्र भावो पदार्थो पदार्थेन युज्यते। यथा इशिः, इशिः अर्थात इच्छा, एषितुम् इच्छति इति इशिः, इशिना अर्थात इच्छया युज्यते। एवं निमन्त्रिः निमन्त्रिणा युज्यते। निमन्त्रयेत् इति निमन्त्रणे लिंग विधौ इत्यर्थः। एतस्य तात्पर्यं निमन्त्रये, निमन्त्रये अर्थात निमन्त्रणार्थक लिंग विधि विषये निमन्त्रये, अत्र निमन्त्र इत्यस्य अन्वयः भवति। अत्र निमन्त्रिणः यः निमन्त्री भवति, यस्य निमन्त्रणं करणीयं भवति, स निमन्त्रिणा तत्र युज्यते। निमन्त्री पदेन तस्य व्यवहारः भवति। अतः तस्य यस्य अर्थस्य अभिधानाय यः प्रत्ययः यत्र कथनीयः सः प्रत्ययः तत्र युज्यते इत्यर्थः। अत्र भाष्यकारः विचारयति विषवः उपन्यासः। अत्र यत् उदाहरणं दृष्टान्तरूपेण भवता दत्तं वर्तते तत् समीचीनं न प्रतिभाति। कथं युक्तं तत्र अन्यत्वं साधन भेदात् काल भेदाच्च, तत्र भिन्नता वर्तते, अन्यत्वं भवति। कथं भवति अन्यत्वं? साधन भेदात्, साधन भेदात् तत्र भेदत्वं, काल भेदाच्च भेदत्वं। युक्तं तत्र एकस्य बाह्यं साधनं सर्वकालश्च प्रत्ययः, तत्र एकस्य बाह्यं साधनं वर्तते, प्रत्ययः सर्वकाले भवति। अतः अत्र कथं युक्तत्वं स्यात्? अपरस्य आभ्यन्तरं साधनं वर्तमानकालस्य प्रत्ययः, अपरस्य अभ्यन्तरं साधनं, एकस्य बाह्यं साधनं भवति सर्वकालस्य प्रत्ययः वर्तते, अपरस्य आभ्यन्तरं साधनं वर्तमानकालस्य प्रत्ययः वर्तते। अतः अत्र कथं अत्र भिन्नता वर्तते? तात्पर्यं किम्? यत्र इशिः इशिना इत्यत्र अत्र बाह्यं साधनं इशा इच्छा एषितुम् इच्छति इति इशिः, अत्र बाह्यं साधनम् इच्छायाः साधनं बाह्यं भवति, तदा इशिः इति भवति। प्रत्ययः सर्वकालस्य प्रत्ययः, सर्वेषु कालेषु सः प्रत्ययः भवति। तत्र
अत्र एवमेव अपरस्य निमन्त्री इत्यत्र निमन्त्रणम् अस्ति इति निमन्त्री अत्र अपरस्य अभ्यन्तरं साधनम् वर्तमानकालस्य प्रत्ययः तात्पर्यं किमस्ति इषितुम् इच्छति इति इषिः अत्र बाह्यसाधनं भोजनादि विषये बाह्यसाधनं भोक्तुम् इच्छति बाह्यसाधनम् अत्र इच्छायाः साधनं बाह्यं वर्तते बाह्यसाधनम् एवं भोजनादिकं भवति सर्वकालः तुम् प्रत्ययः सर्वकाले भवति तुमनर्थे अत्र इ प्रत्ययः वर्तते अत्र समानकर्तृकेषु तुम् कालमात्रे विधीयते अतः तुमनार्थे अत्र तत्र वर्तते इषि इत्यत्र एवं यत द्वितीयं वर्तते निमन्त्री इति निमन्त्रिश्च निमन्त्रिणा इत्यत्र अत्र निमन्त्रम् इच्छति इति निमन्त्री अत्र इशिरेव कर्म अन्यत् कर्म न भवति अतः अत्र अभ्यन्तरं साधनं भवति एवं प्रकृत्यर्थात् अभ्यन्तरः भवति सः एवं अत्र यः प्रत्ययो वर्तते सः वर्तमानकाले भवति अत्र एवं रूपेण अत्र उभयोः विषये तत्र भेदः वर्तते किन्तु अत्र स्त्रीत्वं यत् वर्तते सर्वत्र स्त्रीत्वम् एकमेव वर्तते काली इत्यत्रापि तेन प्रत्ययेन उच्यते एवं तरप् प्रत्ययेनापि तदेव स्त्रीत्वम् उच्यते एवं गार्गाणि इत्यत्र यः प्रत्ययेनापि तत्र अपत्यार्थ तत्र उच्यते स्फ इत्यत्रापि अपत्यार्थः उच्यते अतः तत्र भेदः भवति अथैकमपि उपलभ्यते भाष्यकारः समाधाति अथ एकमपि उपलभ्यते किञ्चातः यद्येकम् उपलभ्यते द्वितीयमपि उपलभ्यताम् अथ एकमपि उपलभ्यते इत्युक्तम् तदा कथं किञ्चातः किमात् यथा यदि एकम् उपलभ्यते द्वितीयम् उपलभ्यताम् एकं प्राप्यते द्वितीयमपि प्राप्नुयात् एकैव अनुमानगम्यं द्वितीयमपि अनुगम्यताम् कथं खट्वादिषु असदपि मृगतृष्णावद् यद् उपलभ्यते लिंगम् मृगतृष्णादिवत् यथा खट्वादिषु असदपि लिंगम् उपलभ्यते अविचारितरमणीयेन च तेन प्रसिद्धः व्यवहारः तेन अविचारितरमणीयेन अर्थात् विचारं विनैव तेन तथा व्यवहारः तत्र सिद्धः भवति एवमेव अत्र अथैकम् उपलभ्यते द्वितीय उपलभ्यताम् अत्र सुख दुख मोहान्या सर्व व्यक्तीनां तत्परिणामः एव इदं विश्वम् गुणानां च प्रवृत्तिर्लिङ्गम् तत्प्रवृत्तेरपि प्रवृत्तिसद्भावात् लिङ्गयोगः अस्ति इति तात्पर्यमस्य भवति एवं एतस्मिन् विषये अग्रे भाष्यकारः विचारेण कथयति कस्य तावत् भवान् एकं गुणं न्यायं मन्यते स्त्रीत्वं नाम अर्थात स्त्रीत्वं यत् गुणं वर्तते तर्हि कथम एकं गुणं न्यायं सर्वत्र मन्यते भवान् कस्य एकं गुणं न्यायं भवान् कस्य एकं स्त्रीत्वम् इति गुणं भवान् न्यायं मन्यते इति प्रश्नः उत्तरं भवति द्रव्यस्य एकं गुणं स्त्रीत्वं मन्यते पुनः प्रश्नः भवति द्रव्ये च भवतः कः सम्प्रत्ययः द्रव्ये भवतः सम्प्रत्ययः ज्ञानं कीदृशः भवति किं नाम द्रव्यम् अर्थात् यदि भवान् कथयति यदि तावत् गुणसमुदायो द्रव्यम् गुणसमुदायो द्रव्यं भवति तर्हि स्त्रीत्वम् द्रव्यम् अन्यान्यपि द्रव्याणि तत्र अन्येपि गुणाः तस्मिन् द्रव्ये भवितुमर्हन्ति यदि तावत् गुणसमुदायो द्रव्यम् इति भवतः कथनं रूपादि सन्निवेशमात्रम् इत्यर्थः
का गतिर्या एते भावाः कृतविहिताः तद्धिताभिहिताश्च चिकीर्षा गोता इति इत्यत्र। या एते भावाः कृत अभिहिता कृत प्रत्ययेन अभिहिता कथिता भवन्ति तद्धित प्रत्ययेन अभिहिता भवन्ति यथा अत्र चिकीर्षा कर्तुमिच्छा चिकीर्षा अत्र यः अत्र तत्र अच प्रत्ययः अप्रत्ययः भवति चिकीर्षा इत्यत्र तेन प्रत्ययेन सह भावः कथ्यते। एवं तत्र गोः भावः गोता अत्र तल प्रत्ययेन सह भावः उच्यते। तो तेषां गुणसमुदायत्वाभावात् स्त्रीत्वं न स्यात् गुणसमुदाय द्रव्यम् इति लक्षणं न युक्तम् इति विषये अत्र एवं भूतः प्रश्नः। अत्र पुनः विचारयन् भाष्यकारः कथयति अथ मतमेतत् कृतभितः भावः द्रव्यवत् भवति अर्थात् कृत प्रत्ययेन अभिहितः कथितः यः भावः सः द्रव्यवत् भवति। स्त्रीत्वमपि स्त्रीत्वेन अभिहितं द्रव्यवत् भवति स्त्रीत्वमपि स्त्रीत्वेन अभिहितं द्रव्यवत् भवति खाली तत्र केवलं तत्र गुणत्वेन न भवति इत्यर्थः। क्वच तावत् दोषः स्यात् दोषः तु कुत्र स्यात् अनेन अनया रीत्या उच्यते दृष्टस्य क्वच तावत् दोषः स्यात् दृष्टस्य च दोषस्य सुसुखः परिहारः दृष्टस्य हि दोषस्य सुसुखः अर्थात् तत्र सामान्येन परिहारः भवति तथा गार्ग्याणि कारीषगन्ध्या कालितरा अत्र तथा तेन रूपेण उभयोः कथनेन अपि तत्र स्त्रीत्वस्य बोधः भवति। इह तत्र कथं भवति उच्यते इह तावत् गार्ग्याणि अत्र शीतकरणात् सामर्थ्यः तत्र ङीष् भवति शीतकरण सामर्थ्यः स्फ इत्यत्र शीत वर्तते तो शीत गौरादिभ्यस्य तत्र ङीष् प्रत्ययः भवति। कारीषगन्ध्या इति वचनाच्च अत्र गन्ध्या इत्यत्र टाप् प्रत्ययः भवति। कालितरा इत्यत्र न यावत् काली तावत् कालितरा इति अत्र यावत् काली तावत् कालितरा इति प्रयोगः नास्ति अपितु प्रकृष्टा काली कालितरा इति भवति। तो यत् शब्दस्वरूपं प्रकर्षे वर्तते तस्य अनुक्तं स्त्रीत्वम् इति कृत्वा अत्र टाप् भवति। यतो हि अत्र काली इति शब्दः केवलं काली इति काल्याः बोधकः किन्तु प्रकृष्टा काली यः शब्द प्रकृष्टा काली यः अर्थस्य बोधकः अत्र तरस् प्रत्ययः तत्र टाप् प्रत्ययः भवति तत्रापि स्त्रीत्वस्य परिज्ञानाय। तो अत्र विशिष्टा कालितरा इति वर्तते। यदप्युच्यते ये च स्त्री इति ईकारः न प्राप्नोति इति भवतः कथनं तदपि शोभनं निपातनात् एतद् भविष्यति तत्र निपातनात् एतत् सिद्धं स्यात्। किं निपातनं स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण अत्र निपातनं स्यात्। इत्थम् अत्र निपातनात् ईकारः भविष्यति तस्य कृते किन्तु स्त्रियाम् इति यत् स्त्रियाम् इति स्त्री इति शब्दः वर्तते अत्र स्त्री इत्यत्र ङीप् न स्यात् स्त्रियाम् इति रूपं कथं स्यात्। स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रे यत् स्त्रियाम् इत्युक्तं वर्तते तेन ज्ञायते स्त्री इत्यत्र ईकारः भवति अर्थात् ङीप् इति प्रत्ययः जायते इत्यर्थः। अग्रे तावत् अत्र सूत्रम् अत्र विचारः भवति स्त्री विषये ज्ञापोः अप्रसिद्धिः अकारान्ताद् दर्शनात्। अत्र स्त्री विषये तत्र ङि प्रत्ययस्य आप इत्यस्य अप्रसिद्धि भवति कथं खट्वा माला स्त्री विषये ज्ञापोः अप्रसिद्धिः खट्वा माला इति स्त्री विषये ये नित्यमेव स्त्रियां वर्तन्ते खट्वा माला तेषाम् अकारान्त प्रकृतित्वम् अवधारयितुं न शक्यते। अतः अत्र ज्ञापो अर्थात् खट्वा इति शब्दः माला इति शब्दः यदा खट्टु इति माल इति प्रसिद्धः स्यात् तदा अजाद्यतश्टाप् इत्यत्र टापि सति खट्वा इति माला इति स्यात्। अतु सर्वदा नित्य स्त्रीत्वात् सर्वदा एव खट्वा इत्येव प्रयोगः भवति माला इत्येव प्रयोगः भवति अतः अत्र अनज्ञापोः अत्र अप्रसिद्धिः स्यात्। अतएव अत्र भाष्यकारः कथयति किं कारणम् अकारान्त अदर्शनात् नहि अकारान्तता
खट्ट इत्यत्र माला इत्यत्र दृश्यते येन जातष्टाप् इति सूत्रेण तथा भवेत्। ननु चेयं दृश्यते अतिखट्वः अतिमालः यत्र दृश्यति। उच्यते अत्र न एषा अकारान्तता, अत्र अकारान्तता नास्ति, अपितु पूर्वं तत्र टाप् इति आपः आस्यात् तस्यैव अत्र ह्रस्वः कृतः भवति। अतः एवं न वक्तुं शक्यते। स्त्री विषय इति प्रतीकमादाय अत्र कैयटः प्रतिपादयति ये नित्यमेव स्त्रियां वर्तन्ते खट्वमालादा तेषाम् अकारान्त प्रकृतित्वम् अवधारयितुं न शक्यते। अकारान्तस्य प्रयोगाभावात् अनेक लिंगेषु तु कुक्कुटादिषु शक्यते अकारान्तत्वं निश्चेतुम् इति भावः। अग्रे तावत् वार्तिकं भवति सर्वेषां तु स्वरवर्णानुपूर्वी ज्ञानार्थम् उपदेशः। ये शब्दाः सन्ति तेषां तथा ज्ञानाय स्वरवर्णानुपूर्वी ज्ञानार्थं तत्र उपदेशः भवति। सर्वेषां तु प्रातिपदिकानां स्वरवर्णानुपूर्वी ज्ञानार्थम् उपदेशः कर्तव्यः। यथा शश इति शशः इति प्रयोगः भवति, शशः इति प्रयोगः न भवति, अर्थात् मूर्धन्यषकारस्य प्रयोगः तत्र न भवति। एवं पलाशः इत्यत्र तालव्यषकारस्य प्रयोगः भवति, पलाश इति मूर्धन्यषकारस्य प्रयोगः न भवति। तो शशः शस इति मा भूत्, पलाशः पलाश इति मा भूत्, मंचकः मंजक इति मा भूत्। अत्र मंचक इत्यत्र चकारः वर्तते, अत्र जकारः न भवति, मंजकः इति प्रयोगः न भवति। अत्र सर्वेषाम् इति पक्षमादाय कैयटः अत्र व्याख्याति शाक्टायन दर्शनेन सर्वशब्दानां व्युत्पत्त्वात् शास्त्रद्वारेण अकारान्तता निश्चीयते इत्यर्थः। अर्थात शकटस्य तोयं तोकम् इति रीत्या सर्वेपि शब्दाः तत्र व्युत्पन्नाः इति कथनं शाक्टायनस्य वर्तते। तद्रीत्या तत्र सर्वशब्दानां व्युत्पद्यत्वात् शास्त्रद्वारेण अकारान्तता निश्चीयते इति तात्पर्यं वर्तते। तत्र यतोहि अत्र तत्र निरुक्ते तथा वर्तते सर्वं नाम धातुजमाः इति निरुक्ते। एवं व्याकरणेपि शकटस्य तोकम् इति भाष्यकारेण उक्तं, ते उपदेश शब्देन व्युत्पादनात् इति कथनं वर्तते भाष्यकारस्य। अग्रे तावत् अत्र सिद्धान्तवार्तिकं वर्तते तस्य सूत्रस्य। तस्मात् सिद्धमेतत्, एतत् सिद्धम् अर्थात् स्त्रियाम् अभिधेयायां वर्तमानं यत् प्रातिपदिकं तस्मात् टावादयः भवन्ति इत्यपि सिद्ध्यति, न कश्चन दोषः। अथवा इयम् इकारान्तता दृश्यते पंचभिः खट्वाभिः क्रीतः पंचखट्वः, दशभिः खट्वाभिः क्रीतः दशः। तो अत्र इयम् अकारान्तता अपि दृश्यते, पंचखट्वः दशखट्वः अत्र तथा दृश्यते। अत्र तथितार्थे द्विगु समासः वर्तते, पंचभिः खट्वाभिः क्रीतः। अर्हात् अत्र ठक प्रत्यय भवितुमर्हेत्, किन्तु तस्मात् अध्यर्थपूर्वात् इत्यस्य लुक् भवति, अतः यत् खट्वः पंचखट्वः इत्येव भवति। लुक् तद्धिलिति प्रत्ययस्य लुकि कृते सति अत्र अकारान्तता दृश्यते, अर्थात् अत्र ह्रस्वः भवति। एवं स्त्रियाम् इति सूत्रस्य व्याख्यानम् अत्र जायते। अनेन किं सिद्ध्यति? यतो हि एतावत् यद् विवेचनं जातम् एतस्मिन् विषये प्रायः अत्र यः विचारः तस्मिन् सूत्रे सञ्जातः, तस्मिन् विचारे तत्र पक्षद्वयं निर्णीतम्। यत् सत्त्वरजतमसाम् येषां यत्र उपचयः सः शब्दः पुल्लिङ्गः भवति, यत्र अपचयः सः शब्दः स्त्रीलिङ्गः भवति, यत्र च वर्तते
समाना स्थिति सह शब्द अत्र नपुंसकलिंग भवति इति एतस्य ज्ञानं अत्र कारितम्। एतस्मिन् विषये अनेके तत्र विचाराः अनेके तर्काः समागताः, तेषां समयेषां समाधानं भगवता भाष्यकारेण विहितम्। एवमेव द्वितीयः पक्षः यः समागतः यत् स्त्रियाम् अविधेयायां तावादयः भवन्ति अथवा स्त्रियां यत् प्रातिपदिकं वर्तते तत्र टावादयः भवन्ति। अत्रापि पूर्वं भाष्यकारः स्त्रियां यत् प्रातिपदिकं वर्तते इति द्वितीयं पक्षमादाय तत्र विचारं स्वीयं कथितवान्। अनन्तरं तत्र स्त्रियाम् अविधेयायाम् इति पक्षमादाय स्वीयं विचारं प्रकटितवान्। उभौ पक्षौ यद्यपि पूर्वं खण्डितौ किन्तु अनन्तरं पुनः भाष्यकारः स्त्रियां च यत् प्रातिपदिकं वर्तते तस्मात् टावादयः भवन्ति इति पक्षमादाय तस्य पक्षस्य पोषणं कृतवान्। अनन्तरम् अथवा पुनरस्त स्त्रियाम् अविधेयायाम् इति पक्षमपि आदाय स्त्रियाम् अविधेयायां वर्तमानं यत् प्रातिपदिकं तस्मात् टावादयः भवन्ति इति पक्षः अत्र पोषितः। अत्र भाष्यदृष्ट्या उभौ अपि पक्षौ समानौ वर्तेते, तथापि पक्षद्वयं पूर्वं निराकृत्य अनन्तरं स्त्रियां यत् प्रातिपदिकं वर्तते तस्मात् टावादयः भवन्ति इति पक्षम् आश्रित्य सः पक्षः पोषितः। अनन्तरम् अथवा पुनरस्त स्त्रियाम् अविधेयायाम् इति पक्षः पुनः अथवेत्यादीनि पोषतः। तो अनेन किं सिद्ध्यति? उभौ अपि पक्षौ समानौ आश्रयणीयौ वा अनयोः कतरः एकः पक्षः आश्रयणीयः इति वा किमत्र विचारणीयं भवेत् इति वयं विचारयितुं प्रभवामः। तस्मिन् विषये प्रवर्तामहे यत् अथवेत्यादिना काचित् अरुचिः अत्र सूच्यते। प्रातिपदिके तत्र स्त्रियां यत् प्रातिपदिकं स्त्रियां प्रातिपदिकम् अर्थात स्त्री बोधकत्वेन वर्तमानं यत् प्रातिपदिकम्, तो स्त्रियां यत् प्रातिपदिकम् तेन बोधकत्वेन वर्तमानं यत् प्रातिपदिकम् इति रूपेण स्यात्। स्त्रियाम् अविधेयायाम् अतः स्त्री अर्थः यः वर्तते अविधेयः वर्तते तत्र वर्तमानं यत् प्रातिपदिकं तस्मात् टावादयः। यद्यपि अर्थतः कश्चन तथा भेदः न भवति, तथापि स्त्रियाम् अविधेयायाम् इति कथनमेव उच्यते। स्त्र्यभिधेयत्वं तत्र केन रूपेण स्यात्? साक्षात् वा तत्र केन रूपेण अत्र? अतएव अत्र एते स्त्रियाम् इत्यधिकारे यानि एतानि अजाद्यतष्टावादय अजाद्यष्टाप् इत्यादि सूत्राणि सन्ति तत्र कथितं वर्तते। तत् अतएव अजादि नाम कारान्तस्य च वाच्यं स्त्रीत्वं, स्त्रीत्वं वाच्यं भवेत्, अविधेयं भवेत्। यतो स्त्रियां यत् प्रातिपदिकं तत्र स्त्रियां यत् प्रातिपदिकं तत्र यत् किंचिदपि रीत्या तत्र तद्रूपेण भवितुमर्हेत्। अत्र स्त्रीत्युक्ते अर्थे अंगीकृत संस्थाने वर्तमानात् प्रातिपदिका स्वार्थे टावादयः इति रूपेण अत्र स्यात्। तद् विशिष्ट स्त्रीवाचकात् शब्दात् इति रूपेण तत्र स्यात्।
स्त्रियाम विधेयाम इत्युक्ते तत्र येऽपि शब्दाः स्त्र्यर्थस्य वाचकाः भवन्ति तत्र वर्तमानात् प्रातिपदिकात् टावादयः भवन्ति इति एव अतः एतदेव उचितम् अत्र वर्तते यत् स्त्रियाम् अविधेयायाम् अत्र वर्तमानात् प्रातिपदिकात् टावादयः भवन्ति इत्येरूपेण एतस्य अर्थः स्वीक्रियते तदा न कश्चन दोषः अयमेव पक्षः भगवता भाष्यकारेण अत्र उपस्थापितः अतएव एतस्य पक्षस्य यावन्तः दोषाः ते सर्वेपि दोषाः निराकृताः भवन्ति इत्येवं रूपेण प्रतिपादितम् अग्रे तावत् यत् सूत्रं वर्तते तस्य विषये वयम् अपरदिने एतस्य विषये विचारयामः अद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारत।